श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं सकलेष्टदायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 1 अध्यायं 10 சிவபெருமான் வரம் அளித்தல். ओं नमः चण्डिकायै ऋषयौ ऊचुः सूतपूर्वं त्वया प्रोक्तं व्यासेन मिततेजसा कृत्वा पुराणमखिलं शुकायाध्यापितं शुभं व्यासेन तु तपस्तप्त्वा कथमुत्पादितः शुकः विस्तरं ब्रूहि सकलं यच्छ्रुतं कृष्णतस्त्वया सूत उवाच प्रवक्ष्यामि शुकोत्पत्तिं व्यासात् सत्यवती सुतात् यतोत्पन्न शुकः साक्षात् योगिनां प्रवरो मुनिः। मेरुशृङ्गे महारम्ये व्यासः सत्यवती सुतः तपश्चचारसोत्युग्रं पुत्रार्थं कृतनिश्चयः जपेन्नैकाक्षरं मन्त्रं वाग्बीजं नारदाच्छ्रुतं ध्यायन् परं महामायां पुत्रकामस्तपोनिधिः अग्नेर्भूमिस्तथा वायोः अन्तरिक्षऋक्षस्य चाप्ययं वीर्येण समितः पुत्रो मम भूयादिति स्मः अतिष्ठत्सद्गताहारः शतसंवत्सरं प्रभुः आराधयन् महादेवं तथैव च सदाशिवां शक्ति सर्वत्र पूज्येति विचार्य पुनः पुनः अशक्तो निन्दते लोके शक्तः आदित्यवसवो रुद्रा मरुतश्चाश्विनौ तथा वसन्ति मुनयो यत्र ये चान्ये ब्रह्मवित्तमाः तत्र हेमगिरे शृङ्गे सङ्गीतध्वनिनादिते तपश्चचार धर्मात्मा व्यासः सत्यवती सुतः ततोऽस्य तेजसा व्याप्तं विश्वं सर्वं चराचरम् अग्निवर्णा जटा जाता पाराशर्यस्य धीमतः ततोऽस्य तेजालक्ष्य भयमाप शचीपतिः दुरासाहं तदा दृष्ट्वा भयत्रस्तं श्रमातुरम् उवाच भगवान् रुद्रो मघवन्तं तथा स्थितं शङ्कर उवाच कथमिन्द्राद्य भीतोऽसि किं दुःखं न त्वेते अहितमिच्छन्ति तापसा सर्वतैव हि इत्युक्तवचनः शङ्करः तमुवाच वृषध्वजं कस्मात् तपस्यति व्यासः को अर्थस्तस्य मनोगतः शिवोवाच पाराशर्यस्तु पुत्रार्थी तपश्चरति दुश्चरं पूर्णवर्षशतं जातं ददां यद्य सुतं शुभं सूत उवाच इत्युक्त्वा वासवं रुद्रो दयया मुदिताननः गत्वा ऋषिसमीपं तु तमुवाच जगद्गुरुः उत्तिष्ठ वासवी पुत्रस्ते भविता शुभः सर्वतेजोमयो ज्ञानी कीर्तिकर्ता तव शूलपाणिं नमस्कृत्य जगाम आश्रमं ममात्मनः स गत्वाश्रममेवाशु बहुवर्षश्रमातुरः अरणीसहितं गुह्यं ममन्ताग्निं चिकीर्षया मन्थनं कुर्वतस्तस्य चित्ते चिन्तापरस्तदा भ्रातुर्बभुव सहसा सुतोत्पत्तौ महात्मनः मन्थनारणिसंयोगान् मन्थनाच्च समुद्भवः पावकस्य यथा तद्वत् कथं मे स्यात् सुतोद्भवः पुत्रारणितुर्याख्याता सा ममाद्य न विद्यते तरुणी रूपसम्पन्ना कुलोत्पन्ना पतिव्रता
सदा बन्धनरूपा च स्वेच्छा सुखविदायिनी शिवोऽपि वर्तते नित्यं कामिनी पाशसंयुतः कथं करोम्यहं छात्रदुर्घटं च गृहाश्रमम् एवं चिन्तयस्तस्य घृताची दिव्यरूपिणी प्राप्ता दृष्टिपथं तत्र समीपे गगने स्थिता तां दृष्ट्वा सञ्चलापाङ्गीं समीपस्थं वराप्सरां पञ्चबाणापरीताङ्गः तूर्णमासीदृतव्रतः चिन्तयामास च तदा किं करोम्यद्य सङ्कटे धर्मस्य पुरतः प्राप्ते कामभावे तु धुरासदे अङ्गी दृष्ट्वाप्सरां च विवशः कथं जातो महातपाः कामं निन्दापि भवतु यदि स्यादतुलं सुखं गृहस्थाश्रमं सम्भूतं सुखदं पुत्रकामदं स्वर्गतं च तथा प्रोक्तं ज्ञानिनं मोक्षदं तथा न भविष्यति तन्नूनं मनया देवकन्यया नारद च मया पूर्वं श्रुतुमस्ति कथानकं यतोर्वशी वशो राजा पराभूतपुरोरवाः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे शिववरदानवर्णनं नाम दशमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।